ॐ खं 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 खड्गहस्तम् विसज्वरहरणम् वेदाङ्गदीपम् खं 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 खड्गरूपम् त्रिभुवननिलयम् देवता सुप्रकाश खं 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 कल्पवृक्षम् मणिमयमकुटम् मायमायास्वरूपम् ॐ इं इन्द्रवन्द्यम् जलनिधिकलनम् सौम्य साम्राज्यलाभम् इं सिद्धयोगम् नतजनसदयम् आर्यपूजाचिताङ्गम् इं सिंहनादम् अमृतकरतलम् आदि अन्त्यप्रकाशम् इं चित्स्व ॐ सं साक्षिरूपम् विकसितवदनम् पिङ्गलाक्षम् सुरक्षम् सं सत्यगेतम् सकलमुनिस्तुतम् शास्त्रसम्पत्करीयम् सं सामवेदम् निपुणसुललितम् नित्यतत्त्वम् स्वरूपम् सं सावत् ॐ रं रक्तवर्णम् दिनकरवदनम् तीक्ष्णम् साकरालम् रं रम्यतेजम् गिरिचलनकरम् कीर्ति पञ्चादिवक्त्रम् रं राजयोगम् सकलसुमनिधिम् सप्तभेदालभेद्यम् रं राक्षसान्तम् सकलदिशयशम् रामदूतम् ॐ अग्निर्भागे मे सारुण हनुमते अस्त्र सत्यसहिताय चोरव्याघ्रपिशाच ब्रह्मराक्षसशाकने डाकने वेताल समूहोच्चाटनाय माम् रक्ष स्वाहा अग्निर्भागे मे सारुण हनुमते अस्त्र सत्यसहिताय चोरव्याघ्र ॐ ऐं ह्रीं श्रीं हनुमते रामदूताय लङ्का विध्वंसनाय अञ्जनी गर्भसम्भूताय काकने डाकने विध्वंसनाय किलिकिलिबुबुकारेण विभीषणाय हनुमद्देवाय ॐ श्रीं ह्रीं ह्रौं ह्रां ह्रूं फट् स्वाहा ॐ अग्निर्भागे मे सारुण हनुमते अस्त्र सत्यसहिताय चोरव्याघ्रपिशाच ब्रह्मराक्षसशाकने डाकने वेताल समूहोच्चाटनाय माम् रक्ष स्वाहा अग्निर्भागे मे सारुण हनुमते अस्त्र सत्यसहिताय चोरव्याघ्र ॐ रं रक्तवर्णम् दिनकरवदनम् तीक्ष्णम् साकरालम् रं रम्यतेजम् गिरिचलनकरम् कीर्ति पञ्चादिवक्त्रम् रं राजयोगम् सकलसुमनिधिम् सप्तभेदालभेद्यम् रं राक्षसान्तम् सकलदिशयशम् रामदूतम् ॐ अग्निर्भागे मे सारुण हनुमते अस्त्र सत्यसहिताय चोरव्याघ्रपिशाच ब्रह्मराक्षसशाकने डाकने वेताल समूहोच्चाटनाय माम् रक्ष स्वाहा ॐ पञ्चवक्त्र महावक्त्र कालवक्त्र गजास्य भृत् दशबाहो महाबाहो महावीर्य महाबल नमो हनुमते रुद्रावताराय पञ्चवदनाय दक्षिणमुखे करालवदनाय नारसिंहाय सकलभूतप्रेतदमनाय रामदूताय स्वाहा